वामाङ्के च विभाति भूधरसुता देवापगामस्तके भाले बालविधुर्गले च गरलं यस्योरशिव्यालराट् सोऽयं भूतिविभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशङ्करः पातु माम् श्रीशङ्करः पातु माम्। अहमस्मि श्रीपति त्रिपाठी कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य स्नातकोत्तर धर्मशास्त्र विभागस्य प्राचार्यः अध्यक्षश्च। सम्प्रति आचार्य कक्षायाः छात्राणाम् अध्यापनाय उपस्थितोऽस्मि। अद्यतनः विषयः वर्तते सूत्रसाहित्यम्। भवन्तः सर्वे जानन्ति यत् धर्मशास्त्रसाहित्यस्य चतुर्षु विभागेषु सूत्रसाहित्यम् अन्यतमम्। वैदिक वाङ्मयमिव धर्मशास्त्रसाहित्यस्यापि चतुर्धा विभाजनं कृतम्। वेदतत्त्वमीमांसकैः वैदिक वाङ्मयस्य विभाजनं बहुधा कृतम्। तत्रादौ पाश्चात्यसमालोचकेन मैक्स मूलर महोदयेन वैदिक वाङ्मयः चतुर्धा विभाजितः। तद्यथा छन्दरूपः, मन्त्ररूपः, ब्राह्मणरूपः, सूत्ररूपश्चेति। अन्यैस्तु संस्कृत वैदिक वाङ्मयस्य कालः दशधा विभक्तः, परन्तु युगस्य प्रवृत्त्याधारेण रचनाशैल्याधारेण वैदिक वाङ्मयः पञ्चधा विभक्तुं शक्यते। ते यथा मन्त्रकालः, संहिताकालः, ब्राह्मणकालः, आरण्योपनिषत्कालः, सूत्रकालश्चेति। प्रयोगसमवेतार्थस्मारको मन्त्रः। वैदिकयुगस्य प्रारम्भो अस्मादेव मन्त्रकालादभूदिति विपश्चितानाम् अभिमतम्। संहिताकाले ऋग्यजुः सामात्मकाः मन्त्राः भिन्नत्वेन संकलिताः अवलोक्यन्ते। ब्राह्मणकाले संहितानां ब्राह्मणग्रन्थानां च व्याख्यानरूपं विरचनम् अभूत्। आरण्यकोपनिषत्काले ब्राह्मणकालान्तर्गत ग्रन्थानां रचना जाता। एतेषु सर्वेष्वेव भागेषु सूत्रकालः अन्यतमः अन्तिमश्च। आवश्यकदृष्ट्या सूत्रकालस्य विवेचनम् अत्र अस्माभिः विधास्यते। वैदिक साहित्यस्यान्तिमकालः सूत्रकाल इत्यत्र नास्ति कश्चित् विसंवादः। वितरिन्स् महोदयस्य मतानुसारं सूत्रसाहित्यं न विशुद्धवैदिकम्। तदन्तर्गतत्वेन श्रौतगृह्यधर्मसूत्राणि तेन स्वीकृतानि। वेदाङ्गसाहित्यस्यापि तदन्तर्गतत्वेन स्थापनं समीचीनं स्यात्। वेदाङ्गेषु कल्पाख्यवेदाङ्गस्यैव प्राधान्यम्। कल्पसूत्रादेव सूत्रकालस्य समारंभः अत्र
नास्ति कश्चित् संदेहलेशोऽपि। अतः कालोऽयं सूत्रकालत्वेनोच्यते। अस्मिन् काले याः रचनाः जाताः तासु अधिकांशग्रन्थाः सूत्रशैल्याम् एव विरचिताः। अस्मिन् काले वेदस्वरूपसम्बन्धी धारणापि भिन्ना जाता। ब्राह्मणकाले मन्त्राः संहिताश्च वेदत्वेन स्वीकृताः आसन्। विचारस्यानुसरणं परवर्तिभाष्यकारैरपि कृतम्। परिशिष्टस्यानुक्रमणिकायाश्च रचना अस्मिन्नेव काले जाता। अतः प्रवहमाने संस्कृतवाङ्मये विकसितेषु विभिन्नेषु साहित्येषु सूत्रसाहित्यम् अन्यतमम्। सूत्रं नाम संक्षिप्ता भाषा इति। सूत्रस्य लक्षणं विद्वद्भिः इत्थं निरूपितम्। अल्पाक्षरमसन्दिग्धं सारवत् विश्वतोमुखम् अस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः। सूत्रग्रन्थाः कल्पशास्त्रस्याङ्गभूताः भवन्ति। श्रीमता विष्णुगुप्तेन ऋग्वेदप्रातिशाख्ये कल्पशब्दस्यार्थः स्पष्टीकृतः। तदनुसारं कल्पो नाम वेदविहितानां कर्मणाम् आनुपूर्वकेन कल्पनाशास्त्रम्। यास्कात् पूर्वमेव सूत्रसाहित्यस्योद्भवो जातः इति महामहोपाध्याय काणे महोदयस्याभिमतम्। सूत्रसाहित्येषु व्याकरण दर्शन धर्मशास्त्रादीनि सूत्राणि अंतर्भवन्ति। धर्मशास्त्रसाहित्ये आलोचितेषु सूत्रेषु गौतम वैउधायन आपस्तंभ धर्मसूत्राणि प्राचीनानि सन्ति। एतेषां कालः ख्रीष्टपूर्वः 600 संवत्सरादारभ्य ख्रीष्टपूर्वः 300 मध्ये भवेदिति काणे महोदयस्याभिमतम्। भारतीय संस्कृत वाङ्मये सूत्रसाहित्यस्य प्राधान्यं निर्विवादेन सर्वैः स्वीक्रियते। विरचनशैली एवास्य विशिष्टा पद्धतिं धत्ते। वैदिक साहित्ये सूत्रकालोऽध्ययनचिन्तनत्वेन विभाति। सूत्रसाहित्यम् एतादृशमेकं शृङ्खलां येन वैदिकसाहित्येन साकं परवर्तिसंस्कृतसाहित्यं संयुज्यते। सूत्रं संक्षेपणात्मकमिति यद्यपि कथ्यते तथापि अनेनैव तस्य शाब्दिकार्थस्यावबोधो सम्यक् नैव जायते। अतः सूत्रं सूत्रमिति कथनम् अलं भवेत्। सूत्रेण सारगर्भित क्षुद्रातिक्षुद्रवाक्यानां ग्रथनं सम्भवति। संक्षिप्तकरणमेवास्य वैशिष्ट्यम्। पाश्चात्यविद्वद्भिः सूत्रशैलेरुपरि आलोचनात्मकरीत्या विचारः कृतः। यद्यपि सूत्राणि व्याकरण दर्शन धर्मशास्त्र आयुर्वेद कामशास्त्र ज्योतिषशास्त्र पुराण तंत्र कर्मकांडादि संस्कृत वाङ्मयान्तर्गत विभिन्नेषु प्रस्थानेषु विद्यन्ते, तथापि कल्पसूत्राङ्गभूतानाम् एतेषां सूत्राणां वर्गीकरणम् अस्माभिः कर्तुं शक्यते। तत्र कल्पसूत्रं संक्षेपतो द्विविधम्। श्रौतसूत्रं स्मार्त सूत्रं चेति। श्रौतसूत्रे
वैदिक धर्मानुष्ठानानां नियमाः प्रकाराश्च प्रतिपादिताः सन्ति। स्मार्तसूत्रं तो धर्मसूत्र गृहसूत्र भेदेन द्विविधम्। धर्मसूत्रे वर्णानाम् आश्रमाणां च समाजे स्थिति सुदृढ़ाय धार्मिक नियमाः विहिताः सन्ति। गृहसूत्रे तो गृह्याग्निसाध्य कर्मणां नियमानुष्ठानानां सुष्ठु प्रतिपादनमस्ति। शुल्वम नाम मापक्रिया। भारतीय ज्यामिति शास्त्रस्य मूलरूपं तत्र निहितमस्ति। कल्पसूत्रस्य वर्गीकरणे मतान्तरमपि दृश्यते। तद्यथा श्रौतसूत्रं, शूलसूत्रं, पितृमेधसूत्रं, प्रवरसूत्रं, गृह्यसूत्रं, धर्मसूत्रं चेति। वैदिक यज्ञादि क्रियासु वेदिमंडल होम कुंडादीनां निर्माणेषु वास्तुकार्येषु च शूलसूत्रस्य आवश्यकता विद्यते। बौधायन आपस्तंभ हिरण्यकेशि सत्याषाढ़ कात्यायन मैत्रायणीय वाराह शूलसूत्राणि तत्र प्रमुखानि भवन्ति। पितुः स्वर्गमनानन्तरं पुत्रेण तन्निकटसम्बन्धिभिर्वा तस्य मृतस्य पितुः सन्तोषाय क्रियमाणमौर्ध्वदेहिकं कर्म पितृमेध कृत्यमेव। तदिदं कर्म यस्मिन् सूत्रग्रन्थे प्रतिपादितमस्ति तदेव पितृमेध सूत्रम्। छात्राः विषयोऽयम् अतीव व्यापकः। भवतां सौविध्याय अस्मिन् प्रथमे भागे मया सूत्रसाहित्यस्य परिचयः समुपस्थापितः। पुनश्च द्वितीयवर्गे द्वितीयभागे वा ये सूत्रसाहित्यविषयकाः अन्ये विषयाः सन्ति तेषाम् उपस्थापनं मया विधास्यते। बहुशः धन्यवादाः।